ओम नमो वेङ्कटेशाय अन्दरकी नमस्कारम् ईरो वीडियो श्रीमेधादक्षिणामूर्तिस्तोत्रम् श्री ॐ गुरुभ्यो नमः ॐ गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः మేధాదక్షిణామూర్తి స్తోత్రం చదివినట్లయితే పిల్లల్లో తెలివితేటలు అధికమవుతాయి మేధాశక్తి పెరుగుతుంది శ్రీ మేధా దక్షిణామూర్తి స్తోత్రం ఓం ఓం ఇత్యేకాక్షరం బ్రహ్మ వ్యాహరం తిత్రయ తస్మై తారాత్మనే మేధా నమః नत्वायं मुनयः सर्वे परं यान्ति दुरासदम् नकाररूपिणे मेधा दक्षिणामूर्तये नमः मोहजालविनिर्मुक्तो ब्रह्मविद्याति यत्पदम् मोकाररूपिणे मेधा दक्षिणामूर्तये नमः भवमासित्ययम् विद्वान् न भवो ह्यभवत्परः भकाररूपिणे मेधा दक्षिणामूर्तये नमः गगनाकारवद्भान्ता मनुभात्यखिलं जगत् घकाररूपिणी मेधा दक्षिणामूर्तये नमः वटमूलनिवासो यो लोकानां प्रभुरव्ययः वकाररूपिणे मेधा दक्षिणामूर्तये नमः तेजोभिर्यस्य सूर्यो सौकालकृप्तिकरो भवेत् ते काररूपिणे मेधा दक्षिणामूर्तये नमः दक्षत्रिपुरसंहारे यःकालविषभञ्जने दकाररूपिणे मेधा दक्षिणामूतये नमः क्षिप्रं भवति वाक्सिद्धि यन्नामस्मरणानृणां क्षिकाररूपिणी मेधा दक्षिणामूतये नमः नाकारवाच्यो यः सूक्तं सन्दीपयति मे मनः नाकाररूपिणे मेधादक्षिणामूर्तये नमः मूर्तयो ह्यष्टधायस्य जगज्जन्मादिकारणम् मूकाररूपिणे मेधादक्षिणामूर्तये नमः तत्त्वम् ब्रह्मासि परममिति यद्गुरुबोधितः स मेधा दक्षिणामूर्तये नमः येयं विदित्वा ब्रह्माद्या ऋषयो यान्ति निर्वृतिं एकाररूपिणी मेधा दक्षिणामूर्तये नमः महतं देवमित्याहु निगमागमयोः शिवः मकाररूपिणे मेधादक्षिणामूर्तये नमः सर्वस्य जगतो ह्यन्तर्बहिर्योव्याप्य संस्थितः ह्यकाररूपिणे मेधा दक्षिणामूर्तये नमः त्वमेव जगतः साक्षी सृष्टिस्थित्यन्तकारणम् मेकाररूपिणे मेधा दक्षिणामूर्तये नमः धामेति धातृसृष्टे यत्कारणं कार्यमुच्यते धाङ्काररूपिणे मेधा दक्षिणामूर्तये नमः प्रकृतिर्यत् परं ध्यात्वा तादात्म्यं याति वै मुनिः प्रकाररूपिणे मेधा दक्षिणामूर्तये नमः ज्ञानिनोऽयमुपास्यन्ति तत्त्वातीतं चिदात्मकं ज्ञाकाररूपिणे मेधा दक्षिणामूर्तये नमः प्रज्ञा सञ्जायते यस्य ध्याननामार्चनादिभिः प्रकाररूपिणे मेधा दक्षिणामूर्तये नमः यस्य स्मरणमात्रेण नरो मुक्तः सबन्धनात् यकाररूपिणे मेधा दक्षिणामूर्तये नमः च वेर्यनेन्द्रियाण्या पूर्विषयेष्विहजाड्यताम् चकाररूपिणे मेधा दक्षिणामूर्तये नमः स्वां ते विदां जडानां यो दूरे तिष्ठति चिन्मयः स्वाकाररूपिणे मेधा दक्षिणामूर्तये नमः हारप्राय फणीन्द्राय सर्वविद्याप्रदायिने మేధాదక్షిణామూర్తీ మేధా ఇది శ్రీ మేధా దక్షిణామూర్తిస్తోత్రం సంపూర్ణం ఓం శ్రీ గురుభ్యో నమ ప్లీజ్ సబ్స్క్రైబ్ ప్లీజ్ లైక్ షేర్ కామెంట్ మరిన్ని శ్లోకాలతో నెక్స్ట్ వీడియోలో కలుద్దాం ధన్యవాదములు